हरि ओम। ओम या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दुषो जहि। उपस्थिताः अस्य गणस्य संयोजकाः संरक्षकाः परामर्शकाः अन्ये च श्रोतारः। अद्याहं पुनः कारकप्रकरणम् अध्यापयितुं भवतां समेषां पुरतः उपस्थितोऽस्मि। यथा भवन्तः जानन्ति यद् इदानीं सप्तमी कारकप्रकरणं प्रचलति। सप्तमी कारकप्रकरणेऽपि यस्य च भावेन भावलक्षणमिति अनुशासनं यावत् इत्यनुशासनपर्यन्तं गतदिवसे व्याख्यानं जातम्। एतदनुशासनानन्तरं यच्च वार्तिकरूपम् अनुशासनं विद्यते अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये च इत्यनुशासनादारभ्य एव अद्य व्याख्यानं कर्तव्यमस्ति। इत्ते अनुशासनादारभ्येव अग्रिमे ग्रन्थे यानि सूत्राणि आगच्छन्ति याश्च पङ्क्तयः वर्तन्ते तेषां समासां पङ्क्तीनां व्याख्यानं रहस्यञ्च वक्तव्यम्। अतः अहं साक्षात् स्वकीयं विषयं समुपस्थापयामि। तत्र अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये च इदं तद्वैपरीत्ये च इत्यनुशासनं वार्तिकरूपम् अनुशासनम्। अस्यानुशासनस्य वाक्चतुष्टयं भवति। तच्च वाक्चतुष्टयमस्ति अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये अर्थात अर्हाणां कर्तृत्वे अर्हाणाम् अकर्तृत्वे अनर्हाणां कर्तृत्वे इत्येवं रीत्या वाक्चतुष्टयं भवति। एतद् भवति किम् अनेन अनुशासनेन? तो यतः सप्तमी प्रकरणं प्रचलति अतः सप्तमी विधाने एव अस्य अनुशासनम् उक्तम्। अतः अनेनानुशासनेनापि सप्तम्याः अनुशासनं करोति। तत्र क्रमेण अहम् उदाहरणं ददामि। यथा च ग्रन्थकारेण अपि उदाहरणं दत्तं यद् सत्सु तरत्सु असन्तः आसते। सत्सु तरत्सु असन्तः आसते। इदानीम् अर्हाणां कर्तृत्वे सप्तमी विभक्तिः भवति। सत्सु तरत्सु असन्तः आसते। तत्र पूर्वं के भवन्ति अर्हाः? तो यस्यां क्रियायां ये उचिताः। अर्हपदेन अत्र तेषामेव ग्रहणं कर्तव्यं यद् यस्यां क्रियायां ये उचिताः ते अर्हाः। तेषां कर्तृत्वे विवक्षिते। येषां क्रियायां ये उचिताः ते अर्हाः तेषां कर्तृत्वे विवक्षिते सति तत्र सप्तमी विभक्तिः भवति। अस्य इदं तात्पर्यं यद् येषां क्रियायां येषां कर्तृत्वम् उचितम् इति अर्हत्वं। येषां क्रियायां यस्य कर्तृत्वम् अनुचितं ते अनर्हत्वम्। तेषाम् अकर्तृत्वे च विवक्षिते सप्तमी भवति। तत्र अर्हाणां कर्तृत्वे महोदयाः हिंदी माध्यमेन अध्यापनं नैव सम्भवति। अहं संस्कृतमाध्यमेनैव अध्यापनं कारयिष्यामि। हिंदी माध्यमेन न सम्भवति। भवताम् इच्छा अस्ति आत्मानं संयोजयन्तु, नास्ति इच्छा चेत् न संयोजयन्तु। किन्तु पाठः संस्कृतमाध्यमेनैव भविष्यति।
अर्हाणां कर्तृत्वे अर्थात येषां क्रियायां ये उचिताः ते अर्हाः तेषां कर्तृत्वे विवक्षिते सप्तमी विभक्तिः भवति। तेषां क्रियायां ये यस्यां क्रियायाम् उचिताः ते अर्हाः इत्यस्य इदमेव तात्पर्यं यद् यथा बह्निना सिञ्चति अस्ति सेकक्रिया किंतु सेकक्रिया निरूपितं करणत्वं बह्नौ न संभवति। यथा सेकक्रिया निरूपितं करणत्वं बह्नौ न संभवति तद्वदेव कुत्रचित् तत्तद् क्रिया निरूपितं कर्तृत्वं न संभवति कुत्रचित् च तत्तद् क्रिया निरूपितं कर्तृत्वं संभवति। अतः अत्र पूर्वं यया क्रिया निरूपितं यत् क्रिया निरूपितं कर्तृत्वं तत्र तेषां कर्तृत्वविवक्षायां सप्तमी विभक्ति भवति। यथा कथयति यथा उदाहरणं ददाति सत्सु तरत्सु असन्तः आसते। अत्र क्रियाद्वयम् एकक्रिया तरणक्रिया एकक्रिया च आसनक्रिया। तत्र तरणरूपा क्रिया तादृशक्रिया निरूपितं कर्तृत्वं विद्यते सत्पदार्थे। यतोहि ये सज्जनाः सन्ति ये शास्त्रानुयायिनः सन्ति ये शास्त्रं मत्वा शास्त्रेषु विहितं यथा कर्म शास्त्रेषु विहितं यत् कर्म येन रूपेण च विहितं तादृशमेव आचरणं कुर्वन्ति चेत् ते भवन्ति सन्तः। अतः सतां सज्जनानां या सत्सु सज्जनेषु तरणक्रिया निरूपितं कर्तृत्वम् उचितं भवति। यतोहि एवं न भवतु यद् ये ज्ञानिनः सन्ति तेषां जनानां मोक्षप्राप्तिः भविष्यति ये च ज्ञानिनः सन्ति तेषां मोक्षप्राप्तिः न स्यात् अथ च ये अज्ञानिनः सन्ति तेषां मोक्षप्राप्तिः स्यात् एवं न भवति। एवं रीत्या ये ज्ञानिनः सन्ति ये शास्त्रं स्वीकुर्वन्ति शास्त्रे यथा विहितं कर्म आचरन्ति शास्त्रेषु यथा विहितं कर्म आचरन्ति ते भवन्ति शताः सज्जनाः ते भवन्ति सज्जनाः तेषु सज्जनेषु तरणक्रिया निरूपितं तेषु सज्जनेषु तरणक्रिया निरूपितं यत् कर्तृत्वं तत् कर्तृत्वम् उचितमेव। अतः तत्कर्तृत्व विवक्षायां सप्तमी विभक्तिः भवति। प्रकृते यत्र आगतं यत्र तरणं वस्तुतः किं भवति एकस्मात् तीरात् परतीरगमनं तरणम् इति तरणपदार्थः। एकस्मात् तीरात् परतीरगमनं तरणं यथा एका नदी विद्यते नद्याः कूलद्वयं नद्याः तटद्वयं कश्चन जनः तस्याः नद्याः एकस्मिन् तटे तिष्ठति एकस्मिन् तटे वर्तते। सः जनः यदि नद्याः एकस्मात् तीरात् परतीरगमनम् इच्छति यदि गमनम् इच्छति तदा निश्चप्रचमेव तस्य नद्याः तरणं कृत्वैव परतीरस्य प्राप्तिः। यदि नदी तरणाय यदि सः न जानाति तरणक्रिया अथ च तरणस्य परतीरगमनस्य परतीरप्राप्तस्य वा किंचिदपि साधनं नास्ति चेत् तदा तस्य जनस्य परतीरप्राप्तिर्न भविष्यति। तद्वदेव अत्रापि अस्मिन् संसारे अस्य संसारस्यापि समुद्ररूपस्य संसारस्यापि तीरद्वयम् एकं तीरं विद्यते बन्धः द्वितीयं च तीरं विद्यते मोक्षः। एवं रीत्या अस्य समुद्ररूपस्य संसारस्य
अस्य समुद्ररूपस्य संसारस्य अपि तटद्वयम् एकं तटं विद्यते बन्धः, द्वितीयं च तटं विद्यते मोक्षः, अथवा एकः तटः विद्यते बन्धः, द्वितीयः तटः विद्यते मोक्षः। अस्य संसारस्य बन्धनरूपं बन्धनात्मकः यः तटः, तस्मिन् तटे सर्वे जीवाः विद्यमानाः सन्ति। तत्र बन्धनरूपात् तटात्, बन्धनरूपात् तीरात् संसारसमुद्रस्य तरणं कृत्वा मोक्षरूपात्मकः यः तटः, तस्य तटस्य प्राप्तिः कर्तव्या। बन्धनरूपात् तटात् मोक्षरूपस्य तटस्य प्राप्तिः विज्ञानाद् विना न भवति। यतोहि समेषाम् आस्तिकदार्शनिकानां मते भिन्नः उपायः कल्पितः वर्तते। यद् बन्धनरूपात् तटात् मोक्षरूपस्य तटस्य प्राप्तये भिन्नः उपायः कल्पितः अस्ति। विभिन्नाः उपायाः कल्पिताः वर्तन्ते। अतः तरणपदार्थः भवति एकस्मात् तीरात् परतीरगमनम्। एवं सति प्रकृते यद् वाक्यमागतं सत्सु तरत्सु असन्तः आसते। तो सत्सु तरत्सु, सत्सु अर्थात ये सज्जनाः सन्ति, ये शास्त्रं स्वीकुर्वन्ति, ये शास्त्रं मत्वा अथवा शास्त्रेषु विहितं यत् कर्म यथा विहितं तथा कर्म विधाय जीवनं यापयन्ति। एवं विधाः ये जनाः भवन्ति, ते भवन्ति सज्जनाः। सज्जनानाम् अधिकारः विद्यते तरणक्रियायां। तरणक्रिया निरूपितं कर्तृत्वम् उचितं सज्जनेषु। यतोहि यः असज्जनः, यः अधार्मिकः, सज्जनः इत्यनेन पदेन धार्मिकः इत्यपि ग्रहणं कर्तव्यं। तो यः धार्मिकः, तस्मिन् धार्मिके तरणक्रिया निरूपितं कर्तृत्वम् उचितं, किन्तु यः अधार्मिकः, तस्मिन् अधार्मिके तरणक्रिया निरूपितं कर्तृत्वं नोचितं। तो यतः तरणक्रिया निरूपितं कर्तृत्वं धार्मिकेषु उचितं वर्तते, यथा मया पूर्वमुक्तं यद् बह्निना सिञ्चति इत्यत्र सेकक्रिया निरूपितं करणत्वं यथा बह्नौ नास्ति बाधितः, तद्वदेव यः अधार्मिकः ते तस्मिन् अधार्मिकेऽपि तरणक्रिया निरूपितं कर्तृत्वं नोचितं। यतोहि यदि अधार्मिकः यः जनः अधार्मिकः, तस्यापि जनस्य यदि बन्धनरूपात् तटात् मोक्षरूपस्य मोक्षरूपस्य तटस्य प्राप्तिर्भविष्यति यदि अधार्मिकस्य जनस्यापि, तदा शास्त्राणां का उपयोगिता। एवं रीत्या अवश्यमेव इदं स्वीकर्तव्यं यद् ये धार्मिकाः सन्ति तेषु तरणक्रिया निरूपितं कर्तृत्वम् उचितं, ये अधार्मिकाः सन्ति तेषु तरणक्रिया निरूपितं कर्तृत्वं नोचितम्। अतः सत्सु तरत्सु असन्तः आसते इत्यत्र तरत्सु इत्यत्र तरणक्रिया तत्र विद्यते। त्रिधातोः सत्रि प्रत्ययकृते सति भवति। तरणक्रिया निरूपितं यत् कर्तृत्वं तत् कर्तृत्वम् उचितं सत्पदबोधे धार्मिकपदे। अतः कर्तृत्वेन विवक्षिते सति तस्मिन् तरत्पदार्थे सत्पदार्थे सप्तमी विभक्तिः सत्सु तरत्सु आसते असन्तः। ये असन्तः ये अधार्मिकः, तेषां जनानां तरणक्रिया निरूपितं कर्तृत्वं नोचितम्, अतः तेषाम् अकर्तृत्वम् उचितं। द्वितीयम् उदाहरणं ददाति। असत्सु तिष्ठत्सु सन्तः तरन्ति। असत्सु तिष्ठत्सु
सन्तः तरन्ति, ये असत्सु, ये असज्जनाः सन्ति, ये अधार्मिकाः सन्ति, तेषु स्थितिक्रियानिरूपितं कर्तृत्वमेव उचितम्, तेषां संसारे स्थितिरेव भवति, असत्सु तिष्ठत्सु। तो ये जनाः अधार्मिकाः सन्ति, तेषां जनानां मोक्षे अधिकारः नास्ति, अतः ते संसारे एव तिष्ठन्ति इति रीत्या तिष्ठन क्रिया निरूपितम् अकर्तृत्वम् असत्सु विद्यते, अधार्मिकेषु विद्यते। तत्र तिष्ठन क्रिया निरूपित कर्तृत्वस्य अधार्मिकत्वे उचितत्वेन, अधार्मिकत्वे उचितत्वेन तत्र कर्तृत्व विवक्षायां कर्तृत्वे विवक्षिते सति सप्तमी विभक्ति भवति असत्सु। सन्तः तरन्ति, तरण क्रिया निरूपितं कर्तृत्वं तु सज्जन पदार्थे धार्मिक पदार्थे विद्यते एव, अतः सन्तः तरन्ति असत्सु तिष्ठत्सु सन्तः तरन्ति इति। इदानीं वैपरीत्यस्य उदाहरणं ददाति। यतोहि अनुशासने किम् उक्तम्, अर्हाणां कर्तृत्वे, अर्हाणां कर्तृत्वे इत्यत्र मया उक्तं यस्यां क्रियायां ये उचिताः ते अर्हाः, यस्यां क्रियायां ये उचिताः ते अर्हाः, यस्यां क्रियायां ये न उचिताः ते अनर्हाः। भवतु कर्तृत्वं तेषां, किन्तु तेषां कर्तृत्वं नोचितं, ये अधार्मिकाः तेषां तेषु अधार्मिकेषु तरणक्रिया निरूपितं कर्तृत्वं नोचितम्। इदानीं वैपरीत्यस्य उदाहरणं ददाति। यद् अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद् वैपरीत्ये च। इदानीं वैपरीत्यस्य उदाहरणं सत्सु तिष्ठत्सु असन्तः तरन्ति। उदाहरणं ददाति। यद्यपि इदं नोचितं, सत्सु तिष्ठत्सु, ये धार्मिकाः सन्ति तेषां स्थितिः संसारे, ये च अधार्मिकाः सन्ति ते तरन्ति। तो ये अधार्मिकाः तेषु अधार्मिकेषु किं तरणक्रिया निरूपितं कर्तृत्वम् उचितं नोचितं। यदि अधार्मिकेषु अपि तरणक्रिया निरूपितं कर्तृत्वम् उचितं स्यात् तदा शास्त्राणां वैयर्थ्यापत्तिः। यतोहि शास्त्रैः यत् प्रतिपादयन्ति यद् मोक्षस्य परमपुरुषार्थस्य मोक्षस्य प्राप्तये, परमपुरुषार्थस्य मोक्षस्य अवाप्तये इदं कर्तव्यम्। एतादृशकार्यविधाने धर्मस्योत्पत्तिः, तेन धर्मेण च मोक्षप्राप्तिः इति भिन्नं मतं समेषां दार्शनिकानां विद्यते मोक्षप्राप्ति विषये। किन्तु कोऽपि दार्शनिकः स्यात्, समेऽपि दार्शनिकाः ऋते ज्ञानान् न मुक्तिः इत्यस्मिन् सिद्धान्ते मतैक्यं वर्तते समेषां दार्शनिकानां। भवतु तद् ज्ञानं पंचविंशति तत्त्वानां ज्ञानं, षोडश पदार्थ तत्त्वानां ज्ञानं, अथवा ब्रह्म ज्ञानम अथवा शब्द ब्रह्म ज्ञानम अथवा रस ज्ञानम, भवतु ज्ञानम भिन्नं भिन्नं, किंतु ऋते ज्ञानान्न मुक्ति इत्यत्र नास्ति केषामपि आस्तिक दार्शनिकानां मतभेदः। एवं रीत्या ये सज्जनाः सन्ति, धार्मिकाः सन्ति, तन्निष्ठा या क्रिया तिष्ठन् मनस्था धात्वर्थ निरूपिता या क्रिया, तेषां क्रियाणां कर्तृत्वं तेषां नोचितम्, अनुचितत्वं वर्तते। अनुचितत्वेपि तद्विवक्षायां सप्तमी विभक्तिः सत्सु इति। सत्सु तिष्ठत्सु असन्तः तरन्ति। एवमेव असत्सु तरत्सु सन्तः तिष्ठन्ति। असत्सु तरत्सु तरणक्रिया निरूपितं कर्तृत्वं नोचितम् अधार्मिकेषु, तथापि तत्र अकर्तृत्वेपि विवक्षायाम्, अकर्तृत्व विवक्षायाम् अनेन अनुशासनेन सप्तमी विभक्तिः
विधीयते अतः असत्सु तरत्सु सन्तः तिष्ठन्ति इति। एवं रीत्या अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये च इति अनुशासनस्य इति वार्तिकस्य वाक्यचतुष्टयं भवति। वाक्यचतुष्टयेषु मध्ये एकैकस्य वाक्यस्य किम् उदाहरणं भवितुमर्हति इति दीक्षितेन कौमुद्यां प्रतिपादितम्। इदानीम् अग्रिमम् अनुशासनं विद्यते षष्ठी चानादरे। षष्ठी चानादरे अर्थात षष्ठी च अनादरे। अनादरे इत्यत्र विषयता सप्तमी। अनादर विषयतायां गम्यमानायां षष्ठी भवति। अनादर विषयतायां गम्यमानायां षष्ठी भवति। अथ च चकारात् सप्तमी भवति। कुत्र भवति? तो यतः एतत् पूर्वं सूत्रं विद्यते यस्य च भावेन भावलक्षणं। यस्य च भावेन भावलक्षणं अनेन सूत्रेण भावलक्षणम् अर्थात क्रिया ज्ञापकं यत्र एका क्रिया क्रियान्तरस्य ज्ञापिका भवति तत्र ज्ञापक क्रियाश्रय वाचकात् प्रातिपदिकात् सप्तमी विभक्ति विधीयते। यत्र एका क्रिया क्रियान्तरस्य ज्ञापिका भवति तत्र ज्ञापक क्रियाश्रय वाचकात् प्रातिपदिकात् सप्तमी विधीयते। यस्य च भावेन भावलक्षणम् इत्यनेन सूत्रेण तत्रैव यदि अनादरः गम्यते अनादर विषयता भवति अनादर विषयता प्रतीयते तत्तेन वाक्येन तदा तु षष्ठी विभक्ति भवति। अथ च चकारात् सप्तमी विभक्ति। अतः पूर्वेण प्राप्तायां षष्ठी पूर्वेण सप्तम्यां प्राप्तायाम् अनेन सूत्रेण षष्ठी विभक्तिः विधीयते। अथ च यतः अस्मिन् सूत्रे चकारः पठितः चकारः अनुक्त समुच्चयार्थः। अस्मिन् सूत्रे सप्तमी नोक्ता किंतु पूर्व सूत्रे सप्तमी उक्ता वर्तते। अतः अस्मिन् सूत्रे अनुक्ताया सप्तमी पूर्व सूत्रे च उक्ताया सप्तमी तस्याः सप्तम्याः समुच्चयं करोति यत्र चकारः। एवं रीत्या इदं वक्तुं शक्यते यस्य सूत्रस्यार्थः यद् अनादराधिके भावलक्षणे भाववतः षष्ठी सप्तम्यौ विभक्तौ स्तः। यत्र अनादराधिक्यं गम्यते तत्र भावलक्षणे ज्ञापक क्रिया ज्ञापक भावलक्षणता ज्ञापक क्रियायां ज्ञापक क्रियाश्रय ज्ञापक क्रियायाः यः आश्रयः ज्ञापक क्रियायाः यः आश्रयः तदाश्रये षष्ठी सप्तमी च विभक्त्यौ स्तः। यथा तदेव दीक्षितं कथयति यद् अनादराधिक्ये भावलक्षणे षष्ठी सप्तम्यौ स्तः। यथा उदाहरणं ददाति यद् रुदतः रुदति प्राव्राजीत। तो रुदतः रुदति अत्र उदाहरणं दत्तं पूर्वं सप्तम्यन्तस्य रुदति अनन्तरं षष्ठ्यन्तस्य उदाहरणं दत्तं। इदं समीचीनं नास्ति यतोहि अनेन सूत्रेण मुख्यतया षष्ठी विधीयते। अतः षष्ठ्यन्तं पदं पूर्वं भवितव्यं। चकारात् सप्तमी विधीयते तो पूर्वम् अनेन सूत्रेण षष्ठी भवति। षष्ठी अभाव पक्षे चकारात् सप्तमी विभक्तिः भवति। अतः षष्ठ्यन्तस्य पदस्य प्रयोजनं पूर्वं कर्तव्यम्। एवं सति रुदतः रुदति प्राव्राजीत। अयमस्ति प्रश्नः यद् कदा गतवान् देवदत्तः कदा संन्यस्तवान् कदा गतवान्। तो संन्यासग्रहणाय देवदत्तः कदा गतवान् इति केनचित् जनेन प्रश्नः पृष्टः। तत्र देवदत्तः गतवान् इदं तु ज्ञानं तस्य अस्ति किन्तु कस्मिन् काले गतवान् इति ज्ञानं नास्ति। अतः एतादृश प्रश्ने
एतादृश प्रश्ने संजाते सति अन्येन जनेन उत्तरं दत्तं यद रुदतः। रुदतः अर्थात रुदतः इत्यत्र रुदतः इत्यत्र रुद धातुः विद्यते। अतः रोदनस्यापि कालः विवक्षितः भवति। रोदनस्यापि कालः निर्धारितः। रोदनस्य कालः निर्धारितः कथं? रोदनस्य कालः कथं निर्धारितः भवितुम् अर्हति? धातुर्विद्यते रुधिर अश्रु विमोचने। रोदनं किं भवति? अश्रु विमोचनम्। अश्रूणां विमोचनं द्विधा भवति। दुःख कारणेन अपि अश्रूणां विमोचनं भवति। कदाचित् एवमपि दृश्यते यद् ये जनाः सहसा अकस्मात् अतीव प्रसन्नताम् अनुभवन्ति, अतीव प्रसन्नता भवति तेषां मनसि हृदि, तेषां जनानामपि ते जनाः अपि अश्रु विमोचनं कुर्वन्ति। अतः भवतु, किन्तु रोदनम् इदमेव यद् अश्रु विमोचनं। किञ्च परञ्च रोदनस्य अश्रु विमोचनस्य कालः किं भो निर्धारितः? किम् इदानीन्तन काले कश्चन कालः निर्धारितः अश्रु विमोचनस्य कृते? तत्तु नास्ति। परन्तु प्रायः बालकानां रोदनं प्रातः काले एव भवति। यदा प्रातः काले बालकाः जागरणं कुर्वन्ति तदानीन्तन काले प्रायः बालकानां रोदनं भवति। अतः अत्र गमनक्रिया तु कदा गतवान् इति गमनक्रिया ज्ञातक्रिया, रोदनक्रिया ज्ञातक्रिया, रोदनक्रिया, अनिर्ज्ञातक्रिया विद्यते गमनक्रिया। तो अनिर्ज्ञात काल का या गमनक्रिया, अनिर्ज्ञाता गमनक्रिया इत्यनेन तात्पर्यम् अनिर्ज्ञात कालाधिकरणिका या गमनक्रिया। तस्याः निर्ज्ञात कालाधिकरण भूता क्रिया रोदनक्रिया। तया रोदनक्रियया ज्ञात कालाधिकरणी भूता या रोदनक्रिया, तया रोदनक्रियया अज्ञात कालाधिकरणी भूता या गमनक्रिया, तस्याः गमनक्रियायाः ज्ञापिका भवति। अर्थात रोदनक्रिया गमनक्रियायाः ज्ञापिका। चिन्तयन्तु, रोदनक्रियायाः आश्रयः कः भवति? अत्र ज्ञापिका क्रिया का विद्यते? ज्ञापिका क्रिया विद्यते रोदनक्रिया ज्ञापिका क्रिया विद्यते। सा च क्रिया अनिर्ज्ञात कालाधिकरणी भूता या गमनक्रिया, तस्याः क्रियायाः ज्ञापिका भवति। एवं सति रोदनक्रियायाः यः आश्रयः, रोदनक्रियाया ज्ञापिकी भूता या क्रिया ज्ञापिकी भूता, अर्थात ज्ञापक क्रियावाचकादेव अत्र सप्तमी, ज्ञापक क्रियावाचकादेव अत्र षष्ठी अथ च सप्तमी। यस्य च भावेन भावलक्षणम् इत्यस्मिन् सूत्रे ज्ञापक क्रियाश्रयवाचकात् सप्तमी जाता अस्ति, न तु ज्ञापक क्रियावाचकात्। अनेन सूत्रेण ज्ञापक क्रियावाचकाद् एव सप्तमी। यतोहि ज्ञापक क्रिया विद्यते रोदनक्रिया, रोदनक्रियायाः वाचकं यत् पदं रुदन इति पदं, रोदनक्रियायाः वाचकं यत् पदं रुदन इति पदं, तद् रुदन पदादेव षष्ठी विभक्तिः जाता इति महद वैलक्षण्यं विद्यते। यस्य च भावेन भावलक्षणमिति सूत्रापेक्षया
षष्ठी अनादरे च इत्यस्मिन् सूत्रे तेन सूत्रेण यस्य च भावेन भावलक्षणमित्यनेन सूत्रेण या इत्यस्मिन् सूत्रे एकः विचारः मया गतदिवसे उपस्थापितः। स्मारयामि यद् ज्ञापक क्रियाश्रय वाचकात् सप्तमी भवति तेन सूत्रेण अथवा ज्ञापक क्रियावाचकात् सप्तमी भवति। यदि ज्ञापक क्रियावाचकात् सप्तमी विभक्ति विधीयते तेन सूत्रेण तदा तो दुह्यमान पदे एव सप्तमी भविष्यति, यतो ज्ञापक क्रियावाचकता दुह्यमान पदे वर्तते। यदि ज्ञापक क्रियाश्रय वाचकात् सप्तमी विधीयते तो ज्ञापक क्रिया दुह्यमान क्रियायाः कर्म विद्यते गो पदार्थः, अतः गो पदादेव सप्तमी विभक्ति भविष्यति, दुह्यमान पदात् न सप्तमी विभक्ति भविष्यति। अतः तत्र किं कर्तव्यं, तत्र आचार्यैः एकः उपायः प्रदर्शितः स्वरीत्या यद् क्रियापदेन तत्र धात्वर्थः, क्रियापदेन च यदा धात्वर्थः स्वीक्रियते धात्वर्थः फलमपि भवति व्यापारोऽपि भवति। अतः फलाश्रयस्य कृतेपि ज्ञापक क्रिया फलाश्रयस्य कृतेपि क्रियाश्रयः इति वक्तुं शक्यते, व्यापाराश्रयस्य कृतेपि क्रियाश्रयः इति वक्तुं शक्यते। तद्वदत्रापि अत्र या ज्ञापक क्रिया रुदनक क्रिया वाचकात् एव अत्र सप्तमी। तो रुदनक क्रिया विद्यते, ज्ञापकी भूता क्रिया रुदनक क्रिया वाचकं पदम रुदनीति, तस्मात् षष्ठी विभक्तिः। अतः रुदतः यदा च षष्ठी न भवति तदा रुदति इति प्राब्राजीत इति। एवं रीत्या तदेव दीक्षितेन उदाहरणं दत्तं, रुदति रुदतः वा प्राब्राजीत। इदानीम् यतः अनेन सूत्रेण अनादराधिक्ये एव सप्तमी विधीयते ज्ञापक क्रियावाचकात् प्रातिपदिकात्, तत्र अनादरं कथं गम्यते, अनादरं कथं बुध्यते द्योत्यते इति प्रतिपादयितुम् इदानीं प्रयतते ग्रन्थकारः। यद् रुदन्तं पुत्रादिकम् अनादृत्य संन्यस्तवान् इत्यर्थः। अस्य वाक्यस्य कः अर्थः, अस्य वाक्यस्य प्रयोगः, अस्य वाक्यस्य उच्चारणं वक्त्रा केन अभिप्रायेण कृतं तद अभिप्रायम् एव इदानीं वदति। यतो हि लोके यमर्थबोधाय शब्द प्रयोगः तदर्थ बोधे एव तस्य वाक्यस्य पदस्य वा साधुता। यदि तदर्थः न बुध्यते चेत् तदा तस्य वाक्यस्य पदस्य वा साधुता न भवति। अतः अस्य वाक्यस्य रुदति रुदतः वा प्राब्राजीत इति वाक्यस्य कमर्थ विशेषं बोधाय वाक्य प्रयोगः कृतः वर्तते, तदेव कथयति यद् किम अभिप्रायकम् इदं वाक्यम्, अनेन वाक्येन कः अस्य वाक्यस्य कः अर्थः, तदेव कथयति। यदि रुदन्तं पुत्रादिकम् अनादृत्य यत् पदं विद्यते तेन पदेन अनादराधिक्यं प्रतीयते। अतः पत्नीपुत्राणाम् इच्छा नासीत् यद् अयं जनः गृहं परित्यज्य संन्यासस्य कृते गच्छेत्, किन्तु अनादृत्य तिरस्कारं कृत्वा सः जनः वैराग्यवशात् तिरस्कारं कृत्वा गतवान्। अतः अनेन वाक्येन अनादरं गम्यते, अनादराधिक्यं च बोध्यते। अतः अनादराधिक्यस्य बोध विवक्षायाम्, अनादराधिक्य बोध दशायाम्, अनादराधिक्य बोधे सति ज्ञापक क्रियावाचकात् प्रातिपदिकात् सप्तमी विभक्ति भवति। रुदन्तं पुत्रादिकम् अनादृत्य संन्यस्तवान् इत्यर्थः। इदानीम् अग्रिमम् अनुशासनं विद्यते। स्वामीश्वराधिपति दायाद असाक्षि प्रतिप्रसूतैश्च
स्वामिन् ईश्वर अधिपति दायाद साक्षिन् प्रतिभू प्रसूत एतेषां शब्दानाम् उच्चारणं यस्मिन् वाक्ये वर्तते तस्मिन् वाक्ये यस्य प्रातिपदिकार्थस्य एतेन पदार्थेन सह अन्वयः संबंधः सूत्रोक्तानि यानि पदानि तत्तदपदजन्यः यः अर्थः तदर्थेन सह यस्य प्रातिपदिकार्थस्य संबंधः तत्संबंध प्रतियोगिवाचकात् प्रातिपदिकात् सप्तमी विभक्ति भवति इति सूत्रस्य सामान्यः अर्थः। परञ्च विचारयन्तु अस्मिन् सूत्रे यावन्त्यपि पदानि सन्ति तावन्ति सर्वे समानार्थकानि सन्ति, पर्यायवाचकत्वेन प्रसिद्धाः सन्ति। यथा स्वामी ईश्वर अधिपति, यह अर्थः स्वामी पदस्य तदेव अर्थः ईश्वर पदस्य तदेव अर्थः अधिपति पदस्य। तर्हि कारणं किमस्ति यद् समानार्थकानाम् अनेकेषां शब्दानाम् उच्चारणं कृतं। किं कारणं यद् स्वामी ईश्वराधिपतीनाम् एकार्थकानां भेदेन उपादानं कृतं। तत्र एतदर्थमेव भेदेन उपादानं कृतं यदि अस्मिन् सूत्रे समानार्थकाः शब्दाः न सन्ति, समानार्थकानां शब्दानाम् उच्चारणं न क्रियते चेत् तदा सूत्रस्य स्वरूपं किं भविष्यति? यतोहि स्वामी शब्द समभिव्याहारे अथ च तदर्थक ईश्वर शब्द समभिव्याहारे अथ च तत्समानार्थक अधिपति शब्द समभिव्याहारे तेषु अर्थेषु अन्वयी यः प्रातिपदिकार्थः तदर्थवाचकात् प्रातिपदिकात् सप्तमी इष्टा। तो यदि समानार्थकानां शब्दानाम् उच्चारणं न क्रियते चेत् तदा सूत्रस्य स्वरूपं किं भविष्यति? तो एवमेव सूत्रस्वरूपं भविष्यति यदि स्वाम्याद्यर्थैः। तो स्वाम्यर्थैः दायाद साक्षि प्रति प्रसूतैश्च यदि एवं सूत्रस्वरूपं स्यात् तर्हि न हि मात्र स्वामी शब्द समानार्थकः केवलम् ईश्वर शब्दः, केवलः ईश्वरः शब्दः, केवलः अधिपतिः शब्दः, किन्तु राजा शब्दः अपि, नृपति शब्दः अपि, भूपति शब्दः अपि स्वामी शब्द समानार्थकः। एवं सति स्वाम्यर्थैः यदि एवम् उच्यते तदा स्वामी शब्द समानार्थकाः यावन्तः अपि शब्दाः सन्ति तेषां समेषां शब्दानां वाक्यप्रयोगे सति सप्तमी विभक्तिः स्यात्। एवं रीत्या किं स्यात् यत् ग्रामस्य राजापि स्वामी शब्द समानार्थकः। स्वामी शब्द समानार्थकत्वेन प्रसिद्धः राजन शब्दः, तस्मिन् राजन पदार्थे ग्राम पदार्थस्य अन्वयः, तत्संबंध प्रतियोगी वाचकं पदं ग्राम पदम्, अतः तस्मात् ग्राम पदादपि सप्तमी विभक्तिः स्यात्। तो ग्रामस्य राजा इत्यस्य स्थाने अशुद्धं वाक्यं स्यात् ग्रामे राजा। अतः ये अर्था स्वामी शब्द समानार्थकाः ये शब्दाः विवक्षिताः, स्वामी शब्द समानार्थकाः सप्तमी अनुशासने ये शब्दाः विवक्षिताः तेषामेव उच्चारणं कृतं, ये च न विवक्षिताः तेषां निवृत्त्यर्थम एव तत् समानार्थकानाम् अनेकेषां शब्दानाम् उच्चारणं कृतम्। अतः इदं वक्तुं शक्यते यद् पर्यायान्तर निवृत्त्यर्थम, पर्यायान्तर
निवृत्त्यर्थम एव समानार्थकानां शब्दानां उच्चारणं कृतम्। स्वामी शब्द समानार्थकानां अनेकेषां शब्दानां उच्चारणं कृतम् पर्यायान्तर निवृत्त्यर्थम्। अतएव ग्रामस्य राजा इत्यत्र भवतु स्वामी शब्द समानार्थकः, किन्तु यतः राजन शब्दस्य उपादानं सूत्रे न वर्तते, अतः अनेन सूत्रेण राजन शब्दसमभिव्याहारे तत्संबंध प्रतियोगी वाचकात् ग्राम पदात् सप्तम्याः अनुशासनम नैव क्रियते। स्वामी ईश्वराधिपति दायाद असाक्षि प्रतिप्रसूतैश्च सप्तभिर्योगे षष्ठी सप्तम्यवस्थः इति दीक्षितः अर्थं लिखति। सप्तभिर्योगे षष्ठी सप्तम्यवस्थः, सप्तभि अर्थात एतस्मिन् सूत्रे सप्त शब्दाः सन्ति। तेषु सप्तसु शब्देषु मध्ये कश्चनपि एकः शब्दः यदि वाक्ये उच्चरितः वर्तते तदा तस्मिन् वाक्ये तदर्थस्य अन्वयी यत् प्रातिपदिकं तस्मिन् प्रातिपदिके सप्तमी विभक्तिः भवति। इदानीं सूत्रस्य प्रयोजनं किमस्ति? पूर्वं सूत्रस्य प्रयोजनं प्रतिपादयति। यद् अस्य सूत्रस्य आवश्यकता का आसीत्? तो इदानीं कथयति षष्ठ्याम् एव प्राप्तायां पाक्षिक सप्तम्यर्थं वचनम्। षष्ठ्याम् एव प्राप्तायाम् अर्थात अत्र ही संबंध सामान्य विवक्षायां षष्ठी विभक्ति प्राप्ता भवति। दायादः अपि षष्ठी विभक्ति प्राप्ता भवति। तत्र पाक्षिक सप्तमी विधानार्थम इदम सूत्रम तदेव कथितं षष्ठ्यामेव प्राप्तायां पाक्षिक सप्तम्यर्थम इदम सूत्रम। उदाहरणं ददाति गवाम गोसु वा स्वामी। गवाम स्वामी गोसु वा स्वामी। तत्र स्वामी पदार्थे गो पदार्थस्य अन्वयः तस्य तत्संबंधस्य प्रतियोगी भूतं प्रातिपदिकं गो इति पदम्। अतः गो पदात् सप्तमी विभक्ति भवति, षष्ठी विभक्ति च भवति। गवाम गोसु वा स्वामी। एवमेव गवाम गोसु वा प्रसूतः स्वामी प्रथमः शब्दः दत्तः। उदाहरणत्वेन प्रथमः शब्दः दत्तः, अन्तिमश्च शब्दः दत्तः। सूत्रे यस्मिन् प्रथमः शब्दः वर्तते स्वामी, अन्तिमः शब्दः वर्तते प्रसूतः। अन्तिमः शब्दः वर्तते प्रसूतः इति। तत्र दीक्षितेन उदाहरणत्वेन प्रथमः शब्दः आदिमः शब्दः प्रदत्तः, अथ च अन्तिमः शब्दः उपात्तः। तदेव गवाम गोसु वा प्रसूतः। गाः एव अनुभवितुं जातः इत्यर्थः। इदानीम् अर्थं वदति। तो गवाम गोसु वा प्रसूतः इत्यत्र प्रसूत पदार्थे गो पदार्थस्य अन्वयः। अतः शासनादिमान पिंड रूपार्थवाचकात् गोपदात् अत्र सप्तमी विभक्तिः अथ च षष्ठी विभक्तिः। अतः गवाम इत्यपि भवति, गोसु इत्यपि भवति। इदानीम् अर्थः कः विद्यते? गवाम गोसु वा स्वामी अथ च गवाम गोसु वा प्रसूतः। तो इदानीम् अर्थं वदति ग्रन्थकारः, गाः एव अनुभवितुं जातः। गाः एव अनुभवितुं जातः इत्यस्य इदं तात्पर्यं वर्तते यद् बहवः जनाः सन्ति, येषां जनानाम् इदं ज्ञानं भवति यद् अयं पशुः कीदृशः। अस्य पशोः यादृशः आकारः, यादृशः आकृतिः विद्यते, यादृशं च शरीरं विद्यते, तत् शरीरं दृष्ट्वा तस्य आकृतिं दृष्ट्वा तेषां ज्ञानं भवति यद् अयं गौः
कियत मात्रायां दुग्धं ददाति कियत मात्रायां पयो ददाति इति। तदेव कथयति यदि गाः एव अनुभवितुं ज्ञातुं गाः एव ज्ञातुं जातः इत्यर्थः। इदानीं एवमेव दायादः इति शब्दः वर्तते। यत्र दायः भवति अंशः, दायः भवति दाय शब्दस्य दीयते इति दायः, दायः अंशः, दायमादत्ते इति दायादः, दायादः इत्यस्यापि अर्थः स्वामी एव अर्थः भवति। दायादपदजन्यः अपि अर्थः स्वामी एव। एवं रीत्या गवां गोषु स्वामी, गवां गोषु ईश्वरः, गवां गोषु अधिपतिः, गवां गोषु दायादः, गवां गोषु साक्षी, गवां गोषु साक्षी, गवां गोषु प्रतिभूः, गवां गोषु प्रसूतः, गवां गोषु प्रसूतः इत्यादि उदाहरणानि भवितुं शक्नुवन्ति। इदानीम् अग्रिमम् अनुशासनम् आगच्छति यद् आयुक्तकुशलाभ्यां च सेवायां। दीक्षितेन अस्य अनुशासनस्य अर्थं लिखति आभ्यां योगे षष्ठी सप्तम्यौ स्यात् तात्पर्ये अर्थे। तो आयुक्त शब्दः कुशल शब्दः, तो आयुक्तश्च कुशलश्च इति आयुक्त कुशलौ ताभ्याम आयुक्त कुशलाभ्याम च असेवायां। यत्र असेवा अर्थस्य प्रतीतिः सेवा, यत्र सेवा अर्थस्य प्रतीतिः नास्ति किन्तु असेवा अर्थस्य प्रतीतिरस्ति। असेवा पदेन किं वक्तव्यमस्ति इति अग्रे अहं कथयिष्यामि। किन्तु असेवायां गम्यमानायां आयुक्त कुशलाभ्यां प्रयोगे षष्ठी विभक्तिः भवति, चकाराच्च सप्तमी विभक्तिः भवति। तदेव कथयति आभ्यां योगे षष्ठी सप्तम्यौ अस्तः तात्पर्ये अर्थे। इदानीम् अस्ति खलु कश्चन सिद्धान्तः यद् वाक्यार्थज्ञाने पदार्थज्ञानं कारणम्। पदार्थज्ञानं तु अस्ति यत्र, किन्तु यत्र किञ्चित् पदं नानार्थक यत्र कश्चन शब्दः नानार्थकः भवति तत्र भवति संशयः यदत्र तस्य शब्दस्य अर्थः कः, कमर्थं बोधयितुम् अस्य शब्दस्य प्रकृते प्रयोगः जातः। अतएव आयुक्त शब्दस्य अर्थः कः भवितुमर्हति। इदानीं दीक्षितः आयुक्त शब्दस्य अर्थं वदति अथ च कुशल शब्दस्य अर्थं वदति। आयुक्तः व्यापारितः, आयुक्त शब्दस्य अर्थः दत्तः व्यापारितः। व्यापारितः इत्यस्य इदं तात्पर्यं यद् कश्चन जनः अस्ति यद् किञ्चित् कार्यं न कर्तुम् इच्छति, तस्य जनस्य अन्यः जनः स्वप्रेरणया कार्ये नियुक्तः। अर्थात तस्य जनस्य अंतःकरणे एवं भूता प्रेरणा जाता, अन्येन जनेन एवं भूतं वाक्यं प्रयुक्तं, यद् वाक्यं श्रुत्वा यानि वाक्यानि श्रुत्वा तस्य जनस्य अंतःकरणे एवं भूतायाः भावनायाः प्रादुर्भावः जातः, यया भावनया सः यत् कार्यं न कर्तुम् इच्छति तत् कार्य कर्तुमपि उत्सहते। अयमेव अर्थः, इदमेव तात्पर्यं विद्यते कस्य आयुक्तः व्यापारितः। यः युक्तः संबंधः, आयुक्तः असमन्तात् युक्तः आयुक्तः, अथवा आंग शब्दः। अत्र आंग शब्दस्य द्वौ अर्थौ भवतः, मर्यादा अविविधि च तां विना मर्यादा तेन सहिता अविविधिः। तो ये अत्र ही अविविधिः गृह्यते, अर्थात
युक्तः संबंधः संबंधिनम् अपेक्षते एव। एवं सति संबंधः अत्र कार्येण सह वक्तव्यः। एवं रीत्या कार्येण सह तस्य संबंधः अस्ति, तदेव कथितं व्यापारितः इति। यस्य तात्पर्यम् इदमेव विद्यते यद् यः जनः यत् कार्यं कर्तुं न इच्छति किन्तु प्रेरणया वाक्यानि च श्रुत्वा तेषाम् अन्तःकरणे एवं भूतायाः भावनायाः एवं भूतानां विचाराणां प्रादुर्भावः जातः यत् तया भावनया सह अनिच्छतपि कार्यं यत् कार्यं न इच्छति तद् कार्यमपि कर्तुम् उत्सहते, तत् कार्यं कर्तुमपि प्रवर्तते इति। तदेव उक्तम् आयुक्तः व्यापारितः। आयुक्तः व्यापारितः। एवं कुशलः इति शब्दः आगतः। कुशलः निपुणः। कुशलशब्दस्य निपुणः अर्थः नैपुण्यञ्च अवध्यंसे नित्यसाकाङ्क्षा। नित्यसाकाङ्क्षता नैपुण्यस्य अवध्यंसे नित्यसाकाङ्क्षता। यतो हि कारणं किमस्ति? निपुणः कुशलः समेषामपेक्षया कुशलः तु ईश्वरः एव भवति। समेषामपेक्षया तु निपुणः ईश्वरः एव भवति। किन्तु लोके यदि तुलना क्रियते, लोके कस्यचित् जनस्य कृते यदि कथ्यते उच्यते यद् अयं निपुणः, तदा त्वरितमेव जिज्ञासा भवति कस्मादपेक्षया निपुणः। अतः भवन्ति एवं भूताः शब्दाः ए अवध्यंसे नित्यसाकाङ्क्षाः भवन्ति। तादृशः एव शब्दः वर्तते निपुणः इति। निपुणः कुशलः निपुणः निपुणशब्दार्थः अवध्यंसे नित्यसाकाङ्क्षा। अतएव दीक्षितेन एवं भूतम् उदाहरणं ददाति यस्मिन् उदाहरणे आयुक्त शब्दस्यापि अर्थस्य प्रतीतिः स्यात्, अथ च कुशलपदजन्यं यद् नैपुण्यं तद् नैपुण्यस्यापि प्रतीतिः स्यात्। यद्यपि यथा उदाहरणं वर्तते यद् हरिपूजने हरिपूजनस्य आयुक्तः कुशलः। हरिपूजने हरिपूजनस्य आयुक्तः कुशलः। हरिपूजने हरिपूजनस्य आयुक्तः कश्चित् जनः अस्ति यः नास्तिकः, कश्चित् जनः अस्ति यः अस्ति नास्तिकः। तस्य हरिपूजने प्रवृत्तिर्न भवति। सः हरिं न पूजयितुम् इच्छति, हरिं पूजयितुं न सः इच्छति। तथापि केनचित् जनेन उपदेशः दत्तः। उपदेशात्मकानि वाक्यानि श्रुत्वा तस्य जनस्य हरिपूजने प्रवृत्तिः जाता। अतः व्यापारितः इति। व्यापारितस्य अर्थस्य समन्वयः भवति अत्र। अथ च हरिपूजने निपुणः। तो हरिपूजने निपुणः अर्थात एतेषाम् अपेक्षया अयं जनः तस्य नैपुण्यं हरिपूजने। एवं रीत्या आयुक्त अर्थस्यापि आयुक्त पदजन्यार्थस्यापि समन्वयः अत्र भवति। कुशल पदजन्यस्यापि अर्थस्य अत्र समन्वयः भवति। यद्यपि ग्रन्थान्तरे व्यापारितः आयुक्तः इत्यस्य उदाहरणं दत्तं वर्तते। कटकरणे आयुक्तः, कटकरणे आयुक्तः, कटकरणे व्यापारितः जातः। अर्थात कटनिष्ठाया करणता अस्ति। कटनिष्ठाया कटकरणे इति आयुक्तः अर्थात तस्य प्रवृत्तिः जाता। ग्रन्थान्तरे इति उदाहरणं दत्तम्। अथ च कटकरणस्य कटकरणे कुशलः, कटकरणे कुशलः। अत्र हि दीक्षितेन उदाहरणं दत्तं यद् हरिपूजने हरिपूजनस्य आयुक्तः कुशलः इति। अर्थात दीक्षितस्य अयं स्वभावः यद्
दीक्षितः यदा उदाहरणत्वेन वाक्यं ददाति तदा तादृशस्यैव शब्दस्य उच्चारणं क्रियते यस्य शब्दस्य उच्चारणे पुण्यं भवति। यथा कटकरणे आयुक्तः हरिपूजने आयुक्तः, अत्र हरिशब्दस्य उच्चारणं जातं। तथा हि अत्र फलद्वयम्। एकञ्च फलं शब्दस्य साधुत्व ज्ञानं कथं जातं, द्वितीयञ्च हरिशब्दस्य उच्चारणे कृते सति हरिशब्दस्य उच्चारणे यत् फलं भवति तत् फल भाग अपि जनः भविष्यति। अग्रिमम् अनुशासनं विद्यते यतश्च निर्धारणम् अनेनापि सूत्रेण षष्ठी सप्तम्यौ अनेनापि सूत्रेण षष्ठी भवति अथ च सप्तमी भवति। एवं रीत्या कुत्र षष्ठी कुत्र च सप्तमी कथं च तत्र निर्धारणं कर्तव्यं तदिदानीं कथयति। दीक्षितेन यतश्च निर्धारणम् इत्यत्र यतः इत्यत्र पंचम्यर्थे तसिः अर्थात यस्मात् निर्धारणं भवति। तत्र निर्धारणपदस्य अर्थः कः इति वक्तुं निर्धारणपदस्य अर्थः कः इति कथयति यद् समुदायात् एकदेशस्य पृथक्करणम्। समुदायात् एकदेशस्य पृथक्करणं कश्चन समुदायः वर्तते, तेभ्यः समुदायेभ्यः अथवा तस्मात् समुदायात् एकदेशस्य पृथक्करणं अत्र पृथक् शब्दः भिन्नार्थकः नास्ति। पृथक्करणं क्रियते अर्थात दूरं क्रियते। एवं निर्धारणम् इति पृथक्करणं निर्धारणं यतः ततः षष्ठी सप्तम्यौ अस्तः। यथा तत्र चत्वारः धर्माः भवन्ति ब्राह्मण क्षत्रिय वैश्य शूद्र इति। एवं रीत्या जाति गुण क्रिया संज्ञाभिः चतुष्टयी शब्दानां प्रवृत्तिः इति भाष्य वाक्यम्। चतुष्टयी शब्दानां प्रवृत्तिः इत्यस्मिन् भाष्य वाक्ये जातिशब्दाः गुणशब्दाः क्रियाशब्दाः संज्ञा इत्यनेन यदृक्षा शब्दाः। अतः जाति गुण क्रिया संज्ञाभिः समुदायात् जाति गुण जाति द्वारा गुण द्वारा क्रिया द्वारा संज्ञा द्वारा वा यस्मात् समुदायात् यस्य पृथक्करणं क्रियते ततः पंचमी यस्मात् समुदायात् पृथक्करणं क्रियते तत्समुदाय वाचकात् प्रातिपदिकादेव षष्ठी सप्तमी विभक्ति भवति। वस्तुतः अस्य सूत्रस्य एकम् उदाहरणं दत्वा पुनः सूत्रार्थः कः वस्तुतः भवति कः सूत्रार्थः भवति अस्य तत् अनन्तरं कथयामि। यथा नृणां नृषु ब्राह्मणः श्रेष्ठः। नृशब्दः नरवाचकः या नराणां नरेषु ब्राह्मणः श्रेष्ठः इति उदाहरणं वक्तुं शक्यते। नृ नरयोर्वृद्धिश्च इत्यस्मिन् वार्तिके नृशब्दः अथ च नरशब्दः आगतः। नृशब्दसमानार्थकः एव नरशब्दः, नरशब्दसमानार्थकः एव नृशब्दः। तदेव कथितं नृपतिः नृणां पतिः नृपतिः इति। तत्र नराणां नरेषु वा ब्राह्मणः श्रेष्ठः। अत्र हि समुदायवाचकत्वेन प्रसिद्धः शब्दः नरशब्दः। यतोहि नर इत्यस्मिन् शब्दे कः धर्मः? नरत्वधर्मः। नरशब्दः नरत्वधर्मावच्छिन्नस्य वाचकः। नरत्वञ्च सर्वेषु धर्मेषु विद्यते अथवा सर्वत्र विद्यते नरत्वम्।
सर्वेषु धर्मेषु विद्यते नरत्वं, ब्राह्मणेषु अपि नरत्वं, क्षत्रियेषु अपि नरत्वं, अथ च वैश्यशूद्रयोरपि नरत्वम्। अतः यतः नरशब्दः नरत्वावच्छिन्नस्य बोधकः, नरत्वावच्छिन्नस्य वाचकः, अतः समुदायवाचकः। तद समुदायवाचकात् नरशब्दात् केनचित् एकेन कारणेन पृथक्करणं कर्तव्यमस्ति, तच्च कारणमस्ति, सच गुणः अस्ति श्रेष्ठत्वमिति। श्रेष्ठत्वेन गुणेन पृथक् करणीयमस्ति। कस्य पृथक् करणीयमस्ति? तो ब्राह्मणस्य। नरत्वावच्छिन्नात् समुदायात् ब्राह्मणस्य पृथक्करणं क्रियते। न हि ब्राह्मणत्वेन तस्य पृथक्करणं। ब्राह्मणेऽपि धर्मद्वयं, ब्राह्मणेऽपि द्वौ धर्मौ स्तः। एकः धर्मः अस्ति तन्निष्ठा जाति ब्राह्मणत्व इति, द्वितीयः धर्मः विद्यते सामान्यभूतः धर्मः नरत्वमिति। ब्राह्मणे नरत्वमपि विद्यते, ब्राह्मणे ब्राह्मणत्वमपि विद्यते। ब्राह्मणे ब्राह्मणनिष्ठायाः ब्राह्मणत्वधर्मः, ब्राह्मणत्वजातिः सा व्याप्यभूता। तद तन्निष्ठ व्याप्यता, निरूपिता, व्यापकता विद्यते नरत्वे। एवं नास्ति यदि ब्राह्मणे नरत्वं नास्ति ब्राह्मणत्वम् अस्ति। नरत्वमपि अस्ति, ब्राह्मणत्वमपि अस्ति, किन्तु जात्या सह पृथक्करणं न क्रियते। जात्या पृथक्करणं नाभीष्टः भवति, किन्तु तन्निष्ठः यः धर्मः, तन्निष्ठः यः गुणः श्रेष्ठत्वरूपः। श्रेष्ठता च केन प्रकारेण आगच्छति इति अन्या कथा। अतः समुदायवाचकः शब्दः नरशब्दः नरत्वावच्छिन्नस्य बोधकः, नृत्वावच्छिन्नस्य च बोधकः। तत्समुदायवाचकात् नृशब्दात् श्रेष्ठत्वरूपेण धर्मेण ब्राह्मणस्य पृथक्करणं क्रियते। तो यतः पृथक्करणं क्रियते तस्मादेव षष्ठी विभक्तिः भवति। अथ च सप्तमी, अतः नृणां नृषु ब्राह्मणः श्रेष्ठः। अस्य सूत्रस्य वस्तुतः अनेन उदाहरणेन किम् आगतम्? अनेन उदाहरणेन इदमेव आगतं यद् एकः शब्दः भवति यः समुदायस्य वाचकः, एकश्च शब्दः भवति यत्र समुदायनिष्ठः यः धर्मः सः धर्मः अपि तिष्ठति, अथ च तदपेक्षया विशेषभूतः व्याप्यभूतः यः धर्मः सः धर्मः अपि तत्र तिष्ठति। तत्र समुदायनिष्ठः यः धर्मः तद्धर्मापेक्षया यः व्याप्यभूतः धर्मः तद्धर्मरीत्या तद्धर्मम् आदाय पृथक्करणं नाभीष्टं, किन्तु अन्यः कश्चन गुणः विद्यते, येन गुणेन तस्य पृथक्करणं क्रियते। यथा नराणां द्विजः श्रेष्ठः, नराणां ब्राह्मणः श्रेष्ठः इति। नरशब्दः नरत्वावच्छिन्नस्य बोधकः। नरत्वञ्च सर्वेषु नरेषु, ब्राह्मणः स्यात्, क्षत्रियः स्यात्, वैश्यः स्यात्, शूद्रो वा स्यात्, नरत्वं सर्वत्र विद्यते। किन्तु नरत्व व्याप्यभूतः धर्मः ब्राह्मणत्वं, क्षत्रियत्वं, शूद्रत्वं, वैश्यत्वं च तत्र व्याप्यभूतः धर्मः। तत्र नरत्वावच्छिन्नस्य बोधकः नरशब्दः। तत्र व्याप्यभूतः धर्मः ब्राह्मणत्वधर्मः। ब्राह्मणत्वधर्मः ब्राह्मणे तिष्ठति, तस्मिन् ब्राह्मणे च नरत्वमपि तिष्ठति, किन्तु नरात् ब्राह्मणस्य पृथक्करणं नरात् द्विजस्य पृथक्करणं क्रियते। तत्र द्विजत्वया ब्राह्मणत्व जात्या न पृथक्करणं क्रियते, किन्तु तन्निष्ठः यः श्रेष्ठधर्मः तं धर्मम् आदाय एव पृथक्करणं क्रियते। अतः निष्कर्षरूपेण अस्य सूत्रस्य अयमर्थः भवितुं शक्नोति यद् जात्यादि विशेषण विशिष्ट यद्धर्मावच्छिन्नस्य, जात्यादि विशेषण विशिष्ट, पुनः कथयामि, जात्यादि विशेषण विशिष्ट यद्धर्मावच्छिन्नस्य
तादृश विशेषण शून्य तद्धर्मावच्छिन्न व्यावृत्त विशिष्ट विधेयवत्तया प्रतिपादनम तद्धर्मावच्छिन्नार्थकात् तद्धर्मावच्छिन्नार्थक पदात् षष्ठी सप्तम्यौ अस्तः षष्ठी सप्तम्यौ भवतः। तो जात्यादि विशेषण विशिष्ट यद धर्मावच्छिन्नस्य जात्यादि विशेषण विशिष्ट यद धर्मावच्छिन्नस्य समन्वयः क्रियताम् नराणां ब्राह्मणः श्रेष्ठः। तर्हि जातिः ब्राह्मणत्वं जात्यादि विशेषण विशिष्टः यः धर्मः जात्यादि विशेषण विशिष्टः यद धर्मः नरत्व धर्मः तद्धर्मावच्छिन्नस्य नरत्वावच्छिन्नस्य तादृश विशेषण शून्य तादृश विशेष अर्थात क्षत्रिय अर्थात ब्राह्मणत्व शून्यम नरत्वम ब्राह्मणत्व शून्यम नरत्वम यतो हि नरत्वम ब्राह्मणेपि तिष्ठति नरत्वम ब्राह्मण भिन्नेपि तिष्ठति। अतः नरत्व धर्मावच्छिन्नः अतः नरत्व धर्मः विशिष्टः विवर्तते अथ च ब्राह्मणत्व विशिष्टः विवर्तते नरत्व धर्मः ब्राह्मणत्व शून्योऽपि वर्तते नरत्व धर्मः। यथा बह्निः धूमाधिकरणेऽपि तिष्ठति धूमाभावाधिकरणेऽपि तिष्ठति तद्वदेव नरत्वं ब्राह्मणत्वाधिकरणेऽपि तिष्ठति नरत्वं ब्राह्मणत्वाभावाधिकरणेऽपि तिष्ठति। यदा नरत्वं ब्राह्मणत्वाधिकरणे तिष्ठति तदा ब्राह्मणत्व विशेषण विशिष्टः नरत्वं तदा ब्राह्मणत्व विशेषण विशिष्टः नरत्वं। यदा ब्राह्मणत्वाभावाधिकरणे नरत्वं तिष्ठति तदा ब्राह्मणत्व विशेषण शून्यं नरत्वं विद्यते। एवं रीत्या यत्र जात्यादि विशेषण विशिष्टः यः धर्मः जात्यादि विशेषण विशिष्टस्य यद् धर्मावच्छिन्नस्य तो जात्यादि यत्र ब्राह्मणत्वं आदिपदेन गुणानामपि ग्रहणं तो जात्यादि विशेषण विशिष्टस्य जात्यादि जातिपदेन ब्राह्मणत्वं तद ब्राह्मण विशेषण विशिष्ट यद् धर्मः नरत्व धर्मः तद्धर्मावच्छिन्नस्य नरत्व धर्मावच्छिन्नस्य तादृश विशेषण शून्य तो तादृश अर्थात ब्राह्मणत्व विशेषण शून्य तद्धर्मः नरत्व धर्मः तद्धर्मावच्छिन्न यद तद्धर्मावच्छिन्न व्यावृत्तत्व विशिष्ट विधेयवत्तया प्रतिपादनं यदि भवति तद्धर्मावच्छिन्नार्थक पदात् षष्ठी सप्तम्यौ भवतः। अत्र हि श्रेष्ठत्व धर्मेण तस्य व्यावर्तनं भवति श्रेष्ठत्व धर्मेण तस्य पृथक्करणं भवति। अतः तद्वाचकात् शब्दात् नर शब्दात् नृ शब्दात् वा षष्ठी सप्तमी विभक्ति भवति। अतः नृणां निषु वा ब्राह्मणः श्रेष्ठा। इदानीं गवां गोषु वा कृष्णा बहुचीरा अत्र गुणत्वेन पृथक्करणं विद्यते। अत्र हि पृथक्करणं गवां गोषु वा कृष्णा बहुचीरा कृष्ण इति गुणवाचकः अतः गुणत्वेन पृथक्करणं वर्तते समुदायात्। इदानीं क्रियाशब्दात् गच्छतां गच्छस्व वा धावन शीघ्रः अत्र शीघ्रगामित्वेन गामित्वं क्रियायां विद्यते किन्तु शीघ्रगामित्वेन पृथक्करणं क्रियते। अथ च अत्र छात्राणां छात्रेषु मैत्रः पटुः छात्राणां छात्रेषु संज्ञावाचकः तत्र पटुत्वेन पृथक् मैत्रस्य पटुत्वेन पृथक्करणम् अभीष्टं भवति। अतः सर्वत्र यत् समुदायात् एकदेशस्य पृथक्करणं विवक्ष्य यत् समुदायात् एकदेशस्य पृथक्करणं भवद्भिः विवक्ष्यते तत् समुदायवाचकात् प्रातिपदिकात् सप्तमी विभक्ति अथ षष्ठी विभक्ति भवति। इदानीं यावत् इदमेव आगतं यत् पृथक्करणमस्ति निर्धारणं विचारयन्तु
समुदायात् एकदेशस्य निर्धारणं भवति। विचारे चिन्तयन्तु, निर्धारणं कस्मात् कस्य भवति? तो समुदायात् एकदेशस्य निर्धारणं। तर्हि एकदेशत्वेन विवक्षितं यत् तत्तु आधेयः भवितुमर्हति, समुदायश्च अधिकरणं भवितुमर्हति। यतोहि समुदायात् एकदेशः, तो एकदेशः किं? समुदायः अधिकरणम्, समुदायः अधिकरणम्, एकदेशः आधेयः। एवं सति एकदेशाभिन्नः यः आधेयः तद आधेयता निरूपित आधारता समुदाये विद्यते। अतो अत्र आधाराधेय भाव संबंध सत्वात् आधारोधिकरणमित्यनेनैव सूत्रेण सप्तमी विभक्ति सिद्धा। अस्य इदं सूत्रं मात्र प्रपंचार्थम। यथा वृक्षे शाखा, शाखानां समुदायः वृक्षः। वृक्षे शाखा इत्यत्र शाखानां समुदायः वृक्षः। तर्हि शाखा अवयवीभूता, वृक्षश्च समुदायभूतः। समुदाये वृक्षे शाखा तिष्ठति, अर्थात शाखानिष्ठ आधेयता निरूपिता अधिकरणता समुदाये भवति, वृक्षे भवति। समुदायत्वेन विवक्षितः यः वृक्षशब्दः तत्र वर्तते। अतः यथा वृक्षे शाखा इत्यत्र आधारोधिकरणमित्यनेन आधाराधेय भाव संबंध विवक्षायामेव सप्तमी विभक्तिः भवति, तद्वदेव अत्रापि समुदायात् एकदेशस्य पृथक्करणं। तो यह एकदेशत्वेन विवक्षितः, यह यद विवक्षितम् एकदेशत्वेन तन्निष्ठ आधेयता निरूपिताधिकरणता समुदायत्वेन विवक्षितं यत् तत्र भवितुमर्हति। एवं रीत्या आधाराधेय भावमादाय एव सप्तमी विभक्ति भवितुमर्हति। इदं सूत्रं प्रपंचार्थम, इदं वचनं प्रपंचार्थम। अतः अस्य सूत्रस्य काचित् आवश्यकता न विद्यते। तदेव दीक्षितेन यद् उदाहरणं दत्तवान् अस्ति, यद् छात्राणां छात्रेषु मैत्रः पठु, एतदग्रे उदाहरणं नास्ति, भवतु। इदानीं एतस्य निर्धारणमिति अनुशासनपर्यन्तं सिद्धान्तकौमुद्याः कारकप्रकरणस्य पाठः जातः। अग्रिमं यद् अनुशासनं विद्यते पंचमी विभक्तेः इति, तदनुशासनम् अत्यधिकमात्रायां व्याख्यानम् अपेक्षते। अतः अहम् इदानीम् अद्य अत्रैव विरमामि। पुनः भगवद्कृपया अग्रिमसप्ताहे कारकप्रकरणं पाठयितुं भवतां समेषां पुरतः उपस्थितो भविष्यामि। प्रसंगे अस्मिन्नहं समेषां स्वागतं व्याहरामि। ये श्रोतारः अस्मिन् गणे संयुक्ताः सन्ति, ये अस्य गणस्य परामर्शकाः सन्ति, ये अस्य गणस्य संचालकाः संरक्षकाः सन्ति, अथ च ये विद्वांसः आचार्याः छात्राः अत्र संयुक्ताः भवन्ति, मां च शृण्वन्ति। अहं तेषां समेषां हृदयेन पुनः पुनः कार्तज्ञं बिभर्मि। अन्ते च भगवन्तं विश्वनाथं पराम्बां जगदम्बां च प्रणम्य, भगवन्तं महाकालं च प्रणम्य, भगवतः हनुमतः चरणकुशेशयोः स्वकीय वाक् पुष्पाञ्जलिं समर्प्य अद्य अत्रैव विरमामि। धन्यवादाः। नमो नमः। सर्वेभ्यो आचार्येभ्यः धन्यवादाः।